नीलाचलाधिवासं तं विश्वनाथं सनातनं चक्रपाणिं जगन्नाथं भक्तानुग्रहकारकं विशालनेत्रं दिव्याङ्गं दारुब्रह्मस्वरूपिणं करुणासागरं देवं पुरुषोत्तममीश्वरं जयन्तं सर्वलोकानां कालचक्रप्रवर्तकम् अनन्तशक्तिसम्पूर्णं परब्रह्म सनातनं त्वं विष्णुस्त्वं परं ब्रह्म त्वं नारायण ईश्वरः त्वं कृष्णस्त्वं जगन्नाथः सर्वलोकैकपालकः त्वं सृष्टिस्त्वं स्थितिदेवत्वं संहारप्रवर्तकः त्वमेव कारणं नित्यं त्वमेव परमं पदं त्वं वेदस्त्वं परं ज्ञानं त्वं मन्त्रः प्रणवः स्वयं त्वं यज्ञस्त्वं तपो नित्यं त्वं मुक्तेः परमं फलं त्वं कालस्त्वं महाकालो दिग्दिगन्तप्रकाशकः त्वं तेजस्त्वं परं ज्योतिः सूर्यकोटिसमप्रभः सुदर्शनधरो देवः पाञ्चजन्यनिनादकः कौमोदकी गदाधारी शार्ङ्गधन्वा जनार्दनः भक्तरक्षाकरं देवं भयहारिणमव्ययं दीनबन्धुं कृपासिन्धुं नमामि पुरुषोत्तमं रथमारूढमव्यक्तं भक्तहृद्गम्यरूपिणं दर्शनादेव संसारबन्धमोचनकारकं लक्ष्मीवल्लभमाद्यन्तं बलभद्रसमान्वितं सुभद्रामध्यसंस्थं तं नीलाद्रौ विराजितं यस्य नाम स्मृतिमात्रे पापकोटिः प्रणश्यति यस्य ध्यानेन नित्यं वै भयमृत्युः पलायते विश्वेश्वरं विश्वनाथं विश्वरूपं सनातनम् अनादिमध्यान्तहीनं नित्यं वन्दे जगद्गुरुं नमो नीलाचलाधीश नमो भक्तप्रियप्रभो नमो जगन्नाथदेव नमस्ते पुरुषोत्तमा ॐ जगन्नाथाय नमः ॐ पुरुषोत्तमाय नमः ॐ नीलाद्रिनाथाय नमः ॐ विश्वपालकाय नमः इति श्री जगन्नाथमहास्तोत्रं सम्पूर्णम्।